अधीत्य बाल्यं जगदां पदे त्वम् उपेत्य पौगण्डवयः मनोज्ञम् उपेक्ष्य वल्सावनम् उल्सवेन प्रावर्तदा गोगणपालनायाम् अधीत्य बाल्यं जगदां पदे त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वल्सावनमुल्सवेन प्रावर्तदा गोगणपालनायाम् उपक्रमस्य अनुगुणा एव सा इयम् उपक्रमास्यानुगुणैव सेयम् मरुत्पुराधीश तव प्रवृत्तिः गोत्रा परित्राणकृते अवतीर्णः तद् एव देव आरभदाः तदा यद् उपक्रमस्यानुगुणैव सेयम् मरुत्पुराधीश तव प्रवृत्ति गोत्रा परित्राणकृतेऽवतीर्ण तदेव देवारभदास्तदा यत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीधामनाम्नः स्वसगस्य वाजा मोदाद् अगाः धेनुग काननं त्वम् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीधामनाम्नः स्वसगस्य वाजा मोदादगाधेनुगकाननं तुम् उत्तालतालीनिवहे त्वदुक्त्या बलेन दूतेद बलेन दोर्भ्यां मृदुः गरः च गरश्चभ्यपदद् पुरस्ताद् फलोत्करः धेनुग दानवः अपि धेनुगदानवोऽपि उत्तालतालीनिवहे त्वदुक्त्या बलेन दूतेद बलेन दोर्भ्यां मृदुगरश्चभ्यपदत् पुरस्तात् फलोत्करो धेनुगदानवोऽपि समुद्यतः धेनुगपालनेऽहं कथं वदं धेनुगम् अद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौग योधारम् अजीगतः त्वम् सुरौगयोधारमजीगतस्त्वम् समुद्यतो धेनुगपालनेऽहं कथं वदं धेनुगमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन
सुरौघयोधारमजीगदस्त्वम् तदीय भृत्यान् अभि जम्बुगत्वेन उपागतान् अग्रजसंयुधः त्वं जम्बूफलानि इव तदा निरास्तः तालेषु गेलन् भगवन् निरास्तः तदीयभृत्यानभिजम्बुगत्वेन उभागतान् अग्रजसंयुधस्त्वं जम्बूफलानीव तदा निरास्ता तालेषु गेलन् भगवन् निरास्ता विनिघ्नति त्वयि अध जम्बुगौघं स नामकत्वाद् वरुणः तदानीं भयाकुलः जम्बुग नामधेयं श्रुतिप्रसिद्धं व्यदित इति मन्ये विनिघ्नति त्वय्यदजम्बुगौघं स नामकत्वाद् वरुणस्तदानीं भयाकुलो जम्बुगनामधेयं श्रुतिप्रसिद्धं व्यदितेति मन्ये तव अवतार अस्य फलं मुरारे संजातम् अद्य इति सुरैः नुतः त्वं सत्यं फलं जातम् इह इति हासि बालैः समं तालफलानि अभुङ्क्ताः तवावतारस्य फलं मुरारे संजातमित्येति सुरैर्नुदस्तुं सत्यं फलं जातमिहेतिहासे बालैः समं तालफलान्यभुङ्क्ता मधुद्रवसृन्ति बृहन्ति तानि फलानि मेधोबरबृन्दि भुक्त्वा तृप्तैः च धृप्तैः भवनं फलौघं वहद्भिः आगाः गलु बालकैः त्वं मधुद्रवसृन्ति बृहन्ति तानि फलानि मेधोबरबृन्दि भुक्त्वा तृप्तैश्च धृप्तैर्भवनं फलौघं वहद्भिरागा गलु बालकैस्त्वं हदः धेनुकः इति उपेत्य फलानि अदद्भिः मधुराणि लोकैः जय इति जीव इति नुतः विभो त्वं मरुत्पुराधीश्वर पाहि रोगाद् हदो धेनुग इत्युपेत्य फलान्यदद्भिर्मधुराणि लोके जयेदि जीवेदि नुदो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्।